आयुष्मान् भवति आगतनं भेद आयुष्मान् भवति तमस आगतनं आयुष्मान् भवति भेद योगमायतं वेद आयुष्मान् भवति पावागतनं आयुष्मान् भवति आगतनं भेद आयुष्मान् भवति वैवर्जन्यस्यागतनं आयुष्मान् भवति भेद योगमायतं वेद आयुष्मान् भवति सर्वभावागतनं आयुष्मान् भवति वत्सरस्यागतनं भेद आयुष्मान् भवति वत्सरस्यागतनं आयुष्मान् भवति योगसदावृष्टितं भेद तत्तेव तिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् गणाधिकाय विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः शङ्खः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो रन्धे प्रचोदयात् दाशरथाय विद्महे जानकी वल्लभाय धीमहि तन्नः श्रीरामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे महाबलाय धीमहि तन्नो हनुमान् प्रचोदयात् वज्रनकाय विद्महे ज्येष्ठतमस्ताय धीमहि तन्नो नारसिंहः प्रचोदयात् निधात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वैश्वानराय विद्महे नारीराय धीमहि तन्नो अग्नि प्रचोदयात् भास्कराय विद्महे महाद्विजकराय धीमहि तन्नो आदित्य प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् पाञ्चजन्याय विद्महे भवानाय धीमहि तन्नः शङ्ख प्रचोदयात् सरस्वत्यै च विद्महे विद्यारूपिण्यै च धीमहि तन्नो वाग्देवी प्रचोदयात् अन्नपूर्णायै विद्महे सर्वसञ्जीविन्यै धीमहि तन्नः कामदकः प्रचोदयात् आख्यागनाय विद्महे कन्याकुमारी तन्नो दुर्गेः प्रचोदयात् उज्जङ्घेशाय विद्महे सर्पराजा धीमहि सुब्रह्मण्यस्वामी प्रचोदयात् भूतराय विद्महे भवपुत्राय धीमहि तन्नो शास्तार प्रचोदयात् हरिहरपुत्राय विद्महे शबरिमले वासाय धीमहि तन्नो अय्यप्पस्वामीः प्रचोदयात् राजाय प्रसेदसागिरे खिरवो वयं वैश्रवणाय कुर्महे समे कामात् कामकामाय मत्यं कामेश्वरो वैश्रवणो ददातुः कुबेराय वैश्रवणाय महाराजाय नमः ओ वेदां ब्रह्मणो वेदामृतेन व्रतां तस्मै ब्रह्म च ब्रह्मा च आजुष्कीर्तिं प्रजातुः प्रातःकालसन्ध्यारेरपुत्रय्यप्पस्वादिवता पूजां करिष्यतिः वेदोक्तसारः मन्त्रपुष्पं समर्पयामि सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा विश्ववन्द्यं विष्णुशम्भो प्रियं सुतं क्षिप्रप्रसादिरतं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा आतङ्कगमनं कारुण्याप्रसागरं सर्वविघ्नहरं देवं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा ईश्वरं देवं अस्मशत्रुविनाशनं अस्मदिष्टप्रदातारं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा गणाधीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा भूतं श्रीनिवासतनुर्भवं शिखिवाहनं शं वन्दे शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा मातापिताः देवो महेश्वरः तं शास्त्रारमहं वन्दे महावैद्यदयाधे स्वामिये शरणमयप्पा सदानन्दः सर्वभूतहृदयापरः रक्ष रक्ष महाबाहो शास्त्रारं तुभ्यं नमो नमः स्वामिये शरणमयप्पा कोमलविशारदं विचित्रवयोपसरवर्णोद्भवतामहस्तं मुक्तुन्धरत्नं गुडं गुडिनाग्रकेशं शास्त्रारं विष्टवरदं शरणं प्रपद्ये स्वामिये शरणमयप्पा रक्षाकरं देवं मासितारिविनाशनं भक्ताभिसरदातारं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा विग्रहं मत्तत्राणपरं देवं शास्त्रारं प्रणमाम्यहं स्वामिये शरणमयप्पा वेदार्थं नित्यशुद्धः पटेन्द्रः तस्य प्रसन्नो भगवान् शास्त्रारं वसुदेवानसे स्वामिये शरणमयप्पा